नववादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। संसदः द्वयोः सदनयोः अद्य वित्तसङ्कल्पनापत्रमभिलक्ष्य अग्रे सारिता स्यात् चर्चा। लोकसभायाम् अनेकदिनानां गतिरोधस्य अनन्तरं गतदिने समारब्धा आसीत् चर्चा। महत्त्वपूर्णानि विधायि कार्याणि सन्ति सूचीबद्धानि। पूर्वसेना प्रमुखस्य नरवणे इत्येतस्य ट्वीट सन्देशस्य अनन्तरं भाजपा इत्येतेन दलेन कृता राहुल गान्धेः त्यागपत्रप्रदानपरा अभियाचना। विदेशयात्राम् अथ धनादिकं विषयमपि आलक्ष्य उत्थापितं गताः प्रश्नाः। तावत् राहुल गान्धेः सदस्यता निरस्तीकरणार्थमपि याचना। पश्चिमबंगाले SIR इति विशेष गहन पुनरीक्षण प्रक्रियामालक्ष्य पुनरेकवारं प्रश्नानि सम्मुखीकरोति ममता प्रशासनम्। शीर्षन्यायालयस्य आदेशस्य अवहेलनायाः अस्ति गम्भीरः आरोपः। बांग्लादेशे अल्पसंख्यकानां सुरक्षाविषये पुनः प्रश्नः। फेब्रुवरी मासस्य 12 दिनाङ्के आयोजयिष्यमाणात् निर्वाचनात् सद्यः प्राक् पुनरपि एकः हिन्दू व्यापारी हतङ्गतः। अपि च एशियन शूटिंग चैंपियनशिप इत्येतस्यां प्रतियोगितायां भारतीयलक्ष्यवेधकानाम् अद्भुतं प्रदर्शनम्। प्राची गायकवाडः जितवती स्वर्णपदकं। तावत् 39 स्वर्णपदकैः 15 रजतपदकैः अथ 12 कांस्यपदकैः तत्र प्रतियोगितायां शीर्षत्वं भजते भारतम्। साम्प्रतं वार्ताः विस्तरेण। संसदः द्वयोः सदनयोः अद्य ऐषमः वित्तसङ्कल्पनापत्रमभिलक्ष्य चर्चा अग्रे सारिता स्यात्। लोकसभायाम् अनेकेषां दिनानां गतिरोधस्य अनन्तरं गतदिने केन्द्रीये वित्तसङ्कल्पनापत्रे चर्चा समारब्धा आसीत्। एतस्मिन् क्रमे सदनयोः चर्चार्थं महत्त्वपूर्णानि विधायि कार्याणि सूचीबद्धानि सन्ति। शासनाधिरूढेन पक्षेण वित्तसङ्कल्पपत्रम् एतत् ऐतिहासिकं प्रतिपादितम्। अथ उक्तं यत् 47-उत्तर-2000 यावत् विकसितभारतस्य निर्माणयात्रायाम् एतत् वित्तपत्रं निर्णायकं भविष्यति। तत्रैव राज्यसभायामपि भाजपादलं समेत्य शासनाधिरूढपक्षसमर्थकैः दलैः वित्तपत्रे कृतङ्गताः घोषणाः देशस्य अर्थव्यवस्थायै उपयोगित्वेन अथ राष्ट्रनिर्माणदिशि महत्त्वपूर्णपदक्रमत्वेन प्रतिपादिताः। उत्तरप्रदेशस्य मुख्यमन्त्रिणः योगी आदित्यनाथस्य कार्यकालस्य अद्य अन्तिमं पूर्णम् अर्थसङ्कल्पनापत्रं प्रस्तुयात्। उत्तरप्रदेश प्रशासनस्य वित्तमन्त्री सुरेश कुमार खन्ना इत्येषः अद्य प्रातः 11 वादने विधानसभायाम् ऐषमः वित्तसङ्कल्पनापत्रं प्रस्तुयात्। उत्तरप्रदेशस्य इदम् अर्थसङ्कल्पनापत्रं जनतायाः अपेक्षाः सुशासनस्य च प्रतिबद्धताः निध्याय निर्मितमस्ति, येन हि निश्चप्रचं प्रदेशे विकासस्य गतिः संवर्धयिष्यते इत्यस्ति प्रशासनस्य कथनम्। पश्चिमबंगालराज्ये गहन पुनरीक्षण प्रक्रियां समाश्रित्य पुनरेकवारं ममता बैनर्जी प्रशासनम् आरोपयुतम् अस्ति। तस्याः उपरि साम्प्रतं सर्वोच्चन्यायालयस्य आदेशस्य अवहेलनायाः गम्भीरः आरोपः प्रख्यापितं गतः अस्ति। अवधातव्यं यत् सर्वोच्चन्यायालयेन निर्दिष्टमासीत् यत् राज्यप्रशासनं निर्वाचनायोगस्य याचनानुसारं ग्रुप बी इत्येतस्य स्तरस्य अधिकारिणः उपलब्धाः भवेयुः, परञ्च अस्य आदेशस्य पालनं नैव जातम् इति। केन्द्रीय मन्त्री अश्विनी वैष्णवः संयुक्तराज्यामेरिकीयेन राजदूतेन सर्जियो गोर इत्येतेन समं संवादं कृतवान्। एतस्य मेलनस्य विषये सामाजिके सञ्जालपटले प्रकाशयन् असौ लिखितवान् यत् भारत-संयुक्तराज्यामेरिकादेशस्य रणनीतिकसम्बन्धानां सुदृढीकरणविषये चर्चा समाचरिता। असौ उक्तवान् यत् मेलनावधौ विभिन्नेषु महत्त्वपूर्णेषु क्षेत्रेषु विशेषतया चर्चा जाता। अश्विनी वैष्णवः आशां प्रकटितवान् यत् ऐषमः
AI इम्पैक्ट समिट इत्येतस्मिन् सम्मेलनावधौ संयुक्तराज्यामेरिकादेशस्य सुदृढसहभागिता अवलोकिता भविष्यति, येन उभयोः देशयोः प्रविधिसहयोगक्षेत्रं नवम् आयामं प्राप्स्यति। नीत्यायोगेन नवदिल्ल्यां विकसितभारतेन अथ नेट जीरो इत्येतेन प्राकृतिकादिवात्येन्धनेन सम्बद्धानि 11 प्रतिवेदनानि प्रकाशितानि। अत्र प्रतिवेदनेषु समग्रप्रारूपे व्यापकार्थिकप्रभावे अथ वित्तीयावश्यकतासु ध्यानप्रकाशितं गतम् अस्ति। प्रतिवेदनानां विमोचनावसरे मुख्यार्थिकपरामर्शदः डॉक्टर वी अनन्तनागेश्वरन् इत्येषः एतानि प्रतिवेदनानि विकसितभारतस्य लक्ष्यावाप्तिदिशि महत्वपूर्णमार्गदर्शकत्वेन प्रतिपादितवान्। केन्द्रीयोद्योगमन्त्री HD कुमारस्वामी इत्येतस्य सार्लौह धातवे प्रकल्पितायाः उत्पादनसम्बद्धायाः प्रोत्साहनयोजनायाः तृतीयचरणस्य अन्तर्गतं 55,000-संख्याकानां समवायानां 85,000-परियोजनाभ्यः सन्धिपत्रं हस्ताक्षरितवान्। एतस्याः उत्पादनसम्बद्धप्रोत्साहनयोजनायाः शुभारम्भः भारतप्रशासनस्य मेक इन इंडिया इत्येतं लक्ष्यं प्राप्तुं तदनु तत्सम्बद्धं दृष्टिकोणं च अधिगन्तुं महत्वपूर्णः पदक्षेपः अस्ति। एतस्मिन् क्षेत्रे भागगृहीतैः समवायैः भूयोपि 11,000 कोटिरूप्यकाणां निवेशः जायते। उद्योगस्य सक्रियां सहभागितां प्रशंसयन् केन्द्रीयमन्त्री HD कुमारस्वामी इत्येषः प्रतिपादितवान् यत् उत्पादनसम्बद्धप्रोत्साहनयोजना भारतप्रशासनस्य प्रमुखा आधारभूतावसंरचना अस्ति, यस्य उद्देश्यं सकलगृहोत्पादं प्रबलीकर्तुं वैश्विकप्रतिस्पर्धायाः संवर्धनमिति अस्ति। भारतं विश्वस्य तृतीयं बृहत्तमं नवीकरणीयोर्जोत्पादकदेशत्वेन समुद्घुष्टमस्ति इति केन्द्रीयमन्त्री प्रह्लाद जोशी इत्यसौ राज्यसभायां प्रचलिते प्रश्नकालावधौ अस्मिन् विषये सूचनां ख्यापितवान्। तत्र हि असौ कथितवान् यत् भारतस्य लक्ष्यं 5 मिलियन मीट्रिक टन मितं यावत् ग्रीन हाइड्रोजन इत्येतस्य उत्पादनस्य अस्ति। अस्यां दिशि वन ग्रीन हाइड्रोजन प्रोजेक्ट इत्याख्यः पदक्षेपः महत्वपूर्णः अस्ति, यः 25,200 नवंबर मासे देशाय समर्पितः जातः। एतस्याः परियोजनायाः क्षमता भूयोपि प्रायः 8300 मेगावाट मिता अस्ति। We are the third largest renewable energy producer in the world today, sir. 5 मिलियन मेट्रिक टन का जो हमारा आज के दिन में टारगेट है, उसमें हमारा एज ऑन नवंबर 2025 21 green hydrogen projects have been commissioned across the country with the total capacity of 8,300 TPA, sir. उत्तराखंड राज्यस्य मुख्यमंत्री पुष्कर सिंह धामी इत्यसौ गतदिने देहरादून नगरे आयोजिते कार्यक्रमावधौ मुख्यमंत्री एकल महिला स्वरोजगार इत्याख्यायाः योजनायाः शुभारम्भं कृतवान्। मुख्यमंत्री एतस्याः योजनायाः प्रथमे चरणे बागेश्वर, देहरादून, नैनीताल, पौड़ी, टिहरी, उधम सिंह नगर जनपदानाम् आहत्य 84,400 संख्याकेभ्यः लाभार्थिभ्यः प्रथमदेयराशित्वेन भूयोपि 45,00,000-त्रिकोटिरूप्यकसमन्वितं धनसंग्रहं DBT इत्येतस्य माध्यमेन लाभार्थिनां वित्तकोशेषु सम्प्रेषितवान्। अत्रान्तरे मुख्यमंत्री पुष्कर सिंह धामी इत्यसौ अभिव्यक्तवान् यत् मुख्यमंत्री एकल महिला स्वरोजगार योजना तत्र महिलाभ्यः सम्मानं, सुरक्षाः, आत्मनिर्भरतां च प्रदास्यति इति। मुख्यमंत्री एकल स्वरोजगार योजना आज प्रारंभ हुई है। ऐसी सभी महिलाएं जो विधवा हैं, परित्यक्ता हैं या किसी कारण से भी अकेले रह रही हैं, एसिड अटैक वाली हैं या कोई विकलांग में हैं, उन सभी को आगे बढ़ने के लिए ये योजना प्रारंभ की गई है और वो अपना रोजगार कर सकती हैं, स्वरोजगार कर सकती हैं और अपने को सशक्त बना सकती हैं। सरकार ने ये योजना प्रारंभ की है और इस योजना के माध्यम से उन सभी को आगे बढ़ने का अवसर मिलेगा। विदेशवार्तायां बांग्लादेशे अल्पसंख्यकानां विरोधे हिंसकगतिविधयः अनारतं जायमानाः सन्ति।
स्थानीयवार्ताभिकरणैः सूचितं यत् बांग्लादेशे मैमनसिंह जनपदस्य त्रिशालोपजनपदे हिंसाचारेभिः पुनरपि एकः हिन्दू व्यापारी हतः। मृतकः 62-वर्षीयः सुषेण चंद्र सरकारः त्रिशाल स्थले MS भाई भाई एंटरप्राइजेज इति नाम्ना व्यापारं करोति स्म। अवधेयं यत् फरवरी मासस्य 12 दिनाङ्के आयोजयिष्यमाणात् निर्वाचनात् प्राक् एषा दुर्घटना समाचरितं गता। राजधान्याः दिल्ल्याः डॉक्टर कर्ण सिंह शूटिंग रेंज इत्यत्र जायमानायां एशियन शूटिंग चैंपियनशिप इत्येतस्यां प्रतियोगितायां भारतीय लक्ष्यवेधकानाम् अद्भुतं प्रदर्शनं जायते। प्रतियोगितायां साम्प्रतं यावत् प्राची गायकवाडः स्वर्णपदकं विजितवती। तावत् 39 स्वर्णपदकैः 15 रजतपदकैः अथ 12 कांस्यपदकैः समं भारतम् एतस्यां प्रतियोगितायां शीर्षत्वं भजते इति अवधानयोग्यम्। एतेन सहैव एतद् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।